सीता रामचंद्र भगवान की दशरथ रामचंद्र भगवान की अयोध्या बाल रामचंद्र भगवान की गुरु विघ्नेश्वर भगवान की ओम शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य स्फुरद्वक्त्राद्या पारिषद्या परश्वदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं सुबन्धर्कं कमर्चन्त प्राप्नुयुर्मानवा शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं च तन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्ष्या पुण्डरीकाक्षं सवैरर्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं ह्यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशोद्भवो बीजं शक्तिर्देवकीनन्दनः श्रीसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकीनन्दनषष्ठेति शक्तिः उद्भवक्षोभयो देव इति परमो मन्त्रः शङ्खवृन्नन्दकी चक्रीति कीलकम् शार्ङ्गधन्वागदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् श्रीसामस्सामगस्सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः
श्री विश्वरूप इति ध्यानम् श्री महाविष्णु प्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमन विलसत्सैकते मौक्तिकानाम् मालामुक्तास्तनस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरधभ्रैरुपरि विरिचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगराशङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्यदृशमिवच्चन्द्रसूर्यौ च नेत्रे कर्णावासा चिरोद्धौर्मुखमपि दहनो यस्य वास्तेयमद्भिः अन्तस्थं यस्य विश्वसुरमरतको भोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुधश्याममायताक्षमलं कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्सान्वितवक्षसम् रुक्मिणी सख्यभामाभ्यां सहितं कृष्णमाश्रये विश्वं विष्णुर्वचत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्तानुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्वष्टा सविष्णस्तविरो ध्रुवः अग्राह्यः शाश्वतो कृष्णो लोहिताक्षप्रदर्शनः प्रभूतस्त्रिगुप्धामा पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञकृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेता प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धा सिद्धिः सर्वादिरच्युतः पुरुषा कपिरमेयात्मा सर्वयोगविनुस्मृतः वसुर्वसुपनासच्च समात्मा संवितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषकृतिः रुद्रो बहुशिरा भद्रर्विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतस्तानुर्वरारोगो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्द्रष्टः चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः सुचिरूर्जितः
अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो मायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् अमेयात्मा महात्रिदृग् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्बरिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वजत्सिंहासन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारतीः अग्रणीग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निभृतात्मा संवृतः सम्प्रमर्दनः अहः संवत्सरो वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदुग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जन्मुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टबुच्चितिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाये वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानक्षाभिविक्रश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः श्रीविष्टप्रकाशनः ओजोस्येतोद्युतिधर प्रकाश आत्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्राशुद्भास्करद्युतिः अमृतांशुद्भवो भानुश्च बिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नादः पवनः पावनो नरः कामः कामकृत्कान्तः कामप्रदः प्रभुः युगादिकृत्युगावर्तो नैकमायो महाजनः अदृश्यो व्यक्तरूपस्य सहस्रजितनन्दजित् इष्टो विशिष्टः शिष्टेष्टा शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अचुरप्रदितप्राणप्राणदो वासवानुजः अपाङ्निग्रधिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणस्तारा शूरः शौरिर्जनेश्वरः अनुकूलशतावर्त पद्मी पद्मनिभीक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भः शरीरवृत् महर्तिवृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमा समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वृक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्थिः परमस्पष्टः पुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणद प्रणवप्रुदुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानुप्रमाणं भेदमव्ययम् अर्धोऽनर्धो महाकोशो महाभोगो महाधनः अनिर्विन्नस्रविष्टो भूधर्मयोगो महामतः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामा समीहनः यज्ञयुजो महेत्यक्ष क्रतुः सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञोद्दानमुत्तमम् सुहृदः सुमुखः सूक्ष्म सुघोषः सुहरः सुहृद मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापना स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुद्धर्मगुद्धर्मी सतसक्षरमक्षरम् अविघ्नाता सहस्रांशुर्विधाता कृतलक्षणः ग्रभस्थनेमि सस्थस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववद्गुरुः
उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतवृद्धोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमा पुरुजित्पुरुषत्तमः विनयोधय सत्यसन्धो दाशार्हा सात्वदम्पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरणन्तात्मा महोदतिशयोऽन्तकः अजो महार्हा स्वाभाव्योजिता मित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्थितसाध्यक्षो महाशुम्भकृतान्तकृत् महावराहो गोविन्दः सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेदास्माङ्गोचितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षा पुष्कराक्षो राक्षो महामनाः भगवान् परमानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर्धारुणो द्रविणप्रदः दिवस्वत्सर्वदृग्यासो वाचस्पतिरयोनिजः श्रीसामासामगः सामा निर्वाणम् भेषकम् भिषक् सन्न्यासकृत्यमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गः शान्तिदस्तष्टा कुमुदकुबलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृतात्मा संक्षेप्ताक्षेमकुच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमताम्बरः श्रीधश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकात्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विदितात्मा विधेयात्मा सत्कीर्ति छिन्न संशयः उभिर्नः सर्वदक्षक्षूरणीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिगतः प्रद्युम्नो मितविक्रमः कालनेमिनिहावीरा शौरिर्शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेव कामपाला कामी कान्तकृदागमः अनिर्देशप्रभुर्विष्णो वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाकविः सव्यस्तवप्रियस्तोत्रम् श्रुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाकविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासस्य यामुनः भूता वासो वासुदेव सर्वासु हृदयो नरः दर्पः दर्पदो दृप्तो दृप्तरोधा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः एको नैकः सवर्गः यद्वत्पदमनोत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गाशङ्गनाङ्गदी वीरः विषमः शून्यो मृताशीलक्षरः अमानीमानदो मान्यो लोकस्वामी त्रिलोकदृत् सुमेधा मेधदो धन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशत्रुभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाकृतः चतुर्मूर्ति चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेदविवेकपात् समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुदन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाबुधो महाघट्टो महाभूतो महानिधिः कुमुदकुन्दरकुन्दा पर्जन्यपावनो निलः अमृताशोऽमृतबभुः सर्वज्ञः सर्वतोमुखः
सुभागः सुलभः सुव्रतः सिद्धो चित्रुजिच्छत्रुतापनः नग्रोधो दुम्बरोऽश्वक्ता शानूरान्ध्रविशूदनः सहस्राक्षिः सप्रजिह्वा सप्तैधा सप्तवाहनः अमुत्तरन गोचिञ्चो भयकृद्भयनाशनः अनुर्गुणद्भुतस्थूलो गुणद्विर्गुणो महान् अधृतस्वादृतस्वास्य प्राग्वंशोभं च वर्धनः भारभुर्करितो योगी योगीशः सर्वकामदः आश्रमश्रमणक्षामा सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्यवान् सात्विकः सत्या सत्यसर्वपरायणः अभिप्राय प्रियर्होः प्रियकृत्प्रीतिवर्धनः विहयासगतिर्ज्योति सुरुचिर्विपुः रविर्विलोचनः सूर्य सविता रविलोचनः अनन्तो हृतबुद्भोक्ता सुखदो नैकदोग्रः अनिर्विघ्नः सदा मर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्ति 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 दक्षिणः अनौद्रकुण्डली चक्री विक्रम मूर्तिदशासनः शर्वाधिकः शद्वसः शिशिरः सर्वरीकरः अक्रूरक्लेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीतिर्मन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भवो लक्ष्मी सुविरो रुचिराङ्गरः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास प्रजागरः ऊर्ध्वः सत्पदाचार प्रणद प्राणवप्पनः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिगः भूर्भवः स्वस्तुरस्तारा सविता प्रतितामहः यज्ञो यज्ञप्रतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभुग्यज्ञगुग्यग्नि यज्ञभुग्यज्ञसाधनः यज्ञान्तदुग्यज्ञगुग्यमन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनः षष्ठाक्षितीशपापनाशनः शङ्खवृन्नन्दकी चक्री शाङ्करन्वागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्री सर्वप्रहरणायुधो नम इति वनमाली गदीशार्घी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदीशागी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदीशागी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु इदीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं यैदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुद्रेः च मानवः वेदाङ्गतो ब्रह्मणस्य क्षत्रियो विदयी भवेत् वैश्यो धनसमुद्रस्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मार्थार्थी च समाप्नुयात् कामानवाप्नुयात् कामी प्रजाति प्राप्नुयात् प्रजाम् भक्तिमान् ह्यः सदोत्थाय शुचित् सद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् पररूपगुणान्वितः रोगातो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गान्यत्यतिरत्याशु पुरुषोत्तमम् सुवर्णाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्यु
कोऽपि जरा व्याधि भयं नैवोपजायते इमं सवनदीयाना श्रद्धा भक्ति समन्वितः युद्धेतात्मा सुखशान्ति श्रीकृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे भूर्महोदरिः वासुदेवस्य वीर्येण विद्रुतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसम् जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजोबलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचारा प्रततं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयप्रितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदा शास्त्रादि विज्ञानमेतत् सर्वं जनार्दन एको विष्णुर्महद्भूतं बृहद्भूतान्यकेशः त्रीलोकान् व्याप्य भूतात्मा भूते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितम् पठेत् इच्छेत् पुरुषश्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतप्रभुमव्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् अर्जुनोवाच पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां त्राता भवति नाथन यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन सुत एव न संशयः उत एव न संशय ॐ नम इति व्यास उवाच वासनात् वासुदेवस्य वासितं भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ॐ नम इति पार्वती उवाच येनोपायेन लघुना विष्णोर्नाम सहस्रकम् पण्डितैः पण्डितैः नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ॐ नम इति ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाय शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः श्रीसहस्रकोटियुगधारिणे नमः ॐ नम इति सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूति ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच चिन्तयन्तो ये जना पर्यपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय चतुष्कृता धर्मसंस्थापनार्थाय सम्भवामि युगे युगे विषण्णा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यज्ञं सकलं परस्मै नारायणायेति समर्पयामि यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमः इति महाभारते शतशास्त्रिकायां संहितायां वैयासिक्यामानुशासन पर्वान्तर्गत अनुशासनिकपर्वणि मोक्षधर्मे भीष्मयुधिष्ठिरसंवादे विष्णोर्दिव्यसहस्रनाम स्तोत्रं नामैकोन पञ्चशताधिक शततमोऽध्यायः श्रीविष्णुसहस्रनाम स्तोत्रं समाप्तम् ॐ तत्सत् सर्वं श्रीकृष्णार्पणमस्तु धर्मो रक्षति रक्षितः सर्वे जनां सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु